साम्यत्वभावानि साम्यत्वयतयः प्रधानकलशे स्वानवन्तां समानवसन्तु शिवा औषधे सन्तु शिवा वनस्पतयः सन्तु अहोरात्रे शिवे स्यातां उत्तरे शुभकर्मण्यविघ्नमस्तु उत्तरोत्तरमाहाराभिवृद्धिरस्तु उत्तरोत्तर शुभाक्रिया सम्पद्यन्ताम् अग्निपुरोगा विश्वेदेवा च प्रियन्ताम् माहेश्वरी पुरोगा मात्र प्रियन्ताम् इन्द्रपुरोगा मरुद्गणा प्रियन्ताम् वसिष्ठपुरोगा ऋषिगणा प्रियन्ताम् विष्णुपुरोगा सर्वे देवा च प्रियन्ताम् आदित्यपुरोगा सर्वे ग्रहा च प्रियन्ताम् ऋषयः छन्दाकुशाचार्या वेदा यज्ञा दक्षिणा च प्रियन्ताम् ब्रह्म च ब्राह्मणा च प्रियन्ताम् ब्रह्मा विष्णु महेश्वरा च प्रियन्ताम् श्रद्धे मेदे प्रियताम् प्रीतान् भगवान् नारायणः प्रीतान् भगवान् पञ्चम्यः प्रीतान् भगवान् स्वामी महासेनः प्रीतान् भगवान् पितामहः सत्या येता आयुः सन्तु पुण्याः काला वाच्यन्ताम् उद्गादेव सकले सामगायसि ब्रह्मपुत्रेव सकले चकुंजसि ऋषे वाजि सुप्तिरपीत्या सर्वतो सकले भद्रमावधा विस्मतो सकले पुण्यमावधा याज्ञा पुण्यामेव लक्ष्मीं संभावयते पुण्यां लक्ष्मीं संस्कृते यत्पुण्यं नक्षत्रं तत्तत्पूर्वीतोमुपशं यथा वै सूर्योदयते अथ नक्षत्रं नयते यावत् तत्र सूर्यो पश्येत् यत्र जगन्यं पश्येत् तावत् दुर्वेदकार्यस्य स्यात् ओम पुण्याहं यावदृते ओम पुण्याहं भवन्तु ब्रवन्तु ओम पुण्या